अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। नीलाञ्जनसमाभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्तेयं चकारस्तवमुत्तमम्। शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं वलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं शौर्यर्नाम बलिर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ॐ शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्ष्यो विभीषणः शितिकण्ठनिभो नीलच्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशो क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगति खञ्जस्तप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा कुशीमरुत्कुबैरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिदृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिमुहूर्तात्मा कर्ता दीनपतिः प्रभुः शमीपुष्यप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छवेः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौर्यच्छायासुतस्य यः पठन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठन्मर्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्नस्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरेस्तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमीपुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधा चान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। श्रीनारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भुच्छनेश्वरः दत्त्वा राज्ञे वरं काम शनिश्चान्तर्दधे तथा। जय जय श्री भविष्य महापुराणे नारद प्रोक्तं शनैश्चरस्तवराज नाम श्री शन्यष्टोत्तरशतनाम स्तोत्रम्। ओं तत्सत् श्री शनेः अर्पणमस्तु। अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। नीलाञ्जनसमाभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्तेयं चकारस्तवमुत्तमम्। शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं वलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु
सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं शौरिर्नाम बलिर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः ॐ शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्ष्यो विभीषणः शितिकण्ठनिभो नीलच्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशो क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिखञ्जस्तप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा कुशीमरुत्कुबैरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिद्रुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिमुहूर्तात्मा कर्ता दीनपतिः प्रभुः शमीपुष्यप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छवेः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठन्मर्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्नस्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरेस्तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमीपुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधा चान्यग्रहाणां च यः पठेत्तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् श्रीमान् जायते नात्र संशयः। श्रीनारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भुच्छनेश्वरः दत्त्वा राज्ञे वरं काम शनिश्चान्तर्दधे तथा। जय जय श्री भविष्य महापुराणे नारद प्रोक्तं शनैश्चरस्तवराज नाम श्री शन्यष्टोत्तरशतनाम स्तोत्रम् ओं तत्सत् श्री शनेः अर्पणमस्तु। अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम् नीलाञ्जनसमाभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्तेयं चकारस्तवमुत्तमम्। शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखीकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं वलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं शौरिर्नाम बलिर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ॐ शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्ष्यो विभीषणः शितिकण्ठनिभो नीलच्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः
नीलांशो क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मंदो मंदगति खंजस्तप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा कुशीमरुत्कुबैरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यहाराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिदृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिमुहूर्तात्मा कर्ता दीनपतिः प्रभुः शमीपुष्यप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छवेः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठन्मर्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्नस्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरेस्तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमीपुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधा चान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् श्रीमान् जायते नात्र संशयः। श्रीनारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भुच्छनेश्वरः दत्त्वा राज्ञे वरं काम शनिश्चान्तर्दधे तथा। जय जय श्री भविष्य महापुराणे नारद प्रोक्तं शनैश्चरस्तवराज नाम श्री शन्यष्टोत्तरशतनाम स्तोत्रम्। ओं तत्सत् श्री शनेः अर्पणमस्तु। अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। नीलाञ्जनसमाभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्तेयं चकारस्तवमुत्तमम्। शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखीकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं वलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं सौरिर्नाम बलिर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ॐ शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्ष्यो विभीषणः शितिकण्ठनिभो नीलच्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशो क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मंदो मंदगति खंजस्तप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा कुशीमरुत्कुबैरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यहाराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः
तुष्टो रुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिद्रुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिमुहूर्तात्मा कर्ता दीनपतिः प्रभुः शमीपुष्यप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छवेः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठन्मर्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्नस्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरेस्तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमीपुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधा चान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। श्रीनारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भुच्छनेश्वरः दत्त्वा राज्ञे वरं काम शनिश्चान्तर्दधे तथा। जय जय श्री भविष्य महापुराणे नारद प्रोक्तं शनैश्चरस्तवराज नाम श्रीशन्यष्टोत्तरशतनाम स्तोत्रम् ओं तत्सत् श्री शनेः अर्पणमस्तु। अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम् नीलाञ्जनसमाभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्तेयं चकारस्तवमुत्तमं शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखीकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं वलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं सौरिर्नाम बलिर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ॐ शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्ष्यो विभीषणः शितिकण्ठनिभो नीलच्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशो क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिखञ्जस्तप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा कुशीमरुत्कुबैरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिद्रुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिमुहूर्तात्मा कर्ता दीनपतिः प्रभुः शमीपुष्यप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छवेः
सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासु तस्य यः पठन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठन्मर्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्नस्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरेस्तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमीपुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधा चान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। श्रीनारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भुच्छनेश्वरः दत्त्वा राज्ञे वरं काम शनिश्चान्तर्दधे तथा। जय जय श्री भविष्य महापुराणे नारद प्रोक्तं शनैश्चरस्तवराज नाम श्री शन्यष्टोत्तरशतनाम स्तोत्रम् ओं तत्सत् श्री शनेः अर्पणमस्तु। अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम् नीलाञ्जनसमाभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्तेयं चकारस्तवमुत्तमं शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखीकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं वलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं सौरिर्नाम बलिर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ॐ शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्ष्यो विभीषणः शितिकण्ठनिभो नीलच्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशो क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जस्तप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा कुशीमरुत्कुबैरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिदृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिमुहूर्तात्मा कर्ता दीनपतिः प्रभुः शमीपुष्यप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छवेः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासु तस्य यः पठन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठन्मर्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्नस्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरेस्तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमीपुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधा चान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत
बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रबन्धनवान् श्रीमान् जायते नात्र संशयः। श्रीनारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भुच्छनेश्वरः दत्त्वा राज्ञे वरं काम शनिश्चान्तर्दधे तथा। जय जय श्री भविष्य महापुराणे नारद प्रोक्तं शनैश्चरस्तवराज नाम श्री शन्यष्टोत्तरशतनाम स्तोत्रम्। ओं तत्सत् श्री शनेः अर्पणमस्तु। अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। नीलाञ्जनसमाभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्तेयं चकारस्तवमुत्तमम्। शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं वलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं सौरिर्नाम बलिर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ॐ शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्ष्यो विभीषणः शितिकण्ठनिभो नीलच्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशो क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जस्तप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा कुशीमरुत्कुबैरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिदृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिमुहूर्तात्मा कर्ता दीनपतिः प्रभुः शमीपुष्यप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छवेः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठन्मर्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्नस्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरेस्तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमीपुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधा चान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रबन्धनवान् श्रीमान् जायते नात्र संशयः। श्रीनारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भुच्छनेश्वरः दत्त्वा राज्ञे वरं काम शनिश्चान्तर्दधे तथा। जय जय श्री भविष्य महापुराणे नारद प्रोक्तं शनैश्चरस्तवराज नाम श्री शन्यष्टोत्तरशतनाम स्तोत्रम्। ओं तत्सत् श्री शनेः अर्पणमस्तु।